नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियावर्गे चतुर्थः पाठः। लट्लकारे अदन्त अङ्गानाम् अङ्गकार्यं कथं भवति इति अद्य पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। धातूनां दशसु गणेषु प्रतिगणं धातुद्वयं स्वीकृत्य तेषां दशसु लकारेषु रूपनिष्पादनं कर्तुं वयं सज्जाः। तत्र मुख्यतः भागद्वयं सार्वधातुकलकाराः अर्धधातुकलकाराः। सार्वधातुकलकारेषु आदौ लट्लकारः स्वीकृतः। तत्र प्रक्रियायां भागत्रयं प्राधान्येन भवति। प्रथमतः सार्वधातुकलकारे धातोः प्रत्ययस्य तिङ् प्रत्ययस्य मध्ये गणविकरणः भवति। प्रथमः भागः धातोः गणविकरणस्य योजनं, द्वितीयः भागः प्रत्ययस्य परिवर्तनं, लकाराधारेण एवं अङ्गाधारेण प्रत्ययस्य परिवर्तनं, ततः अङ्गं प्रत्ययः एतयोः योजनम् इत्येवं भागत्रयं ज्ञातव्यं भवति। तत्र प्रथमः भागः अस्माभिः दृष्टः। विकरणप्रत्ययः भवति। विकरणप्रत्यये सामान्यतः गुणः भवति। शप् प्रत्ययः चेत् गुणः भवति। अनदन्तेषु अङ्गेषु गुणः न भवति। तृतीयगणे श्लौ इति शपः लुकि कृते द्वित्वं भवति। अभ्यासकार्याणि भवन्ति। तानि सर्वाणि कार्याणि कृत्वा एतद्रूपं सिद्ध्यति। तत्र प्रथम चतुर्थ षष्ठ दशमगणेषु भ्वादिः दिवादिः तुदादिः चुरादिः एतेषु गणेषु अङ्गम् अदन्तं भवति। ह्रस्व अकारान्तम् अङ्गं भवति। अन्यत्र अदादौ स्वादौ रुधादौ तनादौ क्र्यादौ च अङ्गम् अनदन्तं भवति, न अदन्तं। तत्र अन्यस्वराः भवितुमर्हन्ति अथवा व्यञ्जनं भवितुमर्हति। न अदन्तम् इत्येव मुख्यं। तृतीयगणे तु अङ्गस्य विशिष्य अभ्यस्तम् इति संज्ञा भवति। उभे अभ्यस्तम् इति सूत्रेण। एवञ्च अङ्गं त्रिविधं सम्पद्यते। द्वितीयः भागः तिङ् प्रत्ययानां विषये ज्ञातव्यम्। एते तिप्तस्थि सिप्तस्थ मिब्वस्मस् ता तां च थासाथां ध्वम् इड् वहि महिङ् इत्येते प्रत्ययाः सर्वेषु लकारेषु समानरीत्या लस्य आदेशत्वेन विधीयन्ते। तत्तल्लकारम् आश्रित्य अङ्गं च आश्रित्य तेषां परिवर्तनं भवति। ततः पूर्वं तत्र इत्संज्ञा अपि भवति। तिप् सिप् मिप् इत्यत्र हलन्त्यम् इत्यनेन पकारस्य इत्संज्ञा भवति। अतः एते त्रयः प्रत्ययाः पित् प्रत्ययाः। अन्ये सर्वेपि तिङ् प्रत्ययाः सार्वधातुकम् अपित् इत्यनेन निद्वद्भावं प्राप्नुवन्ति। इट् महिङ् इत्यत्र अपि हलन्त्यम् इत्यनेन इत्संज्ञा भवति। अन्यत्र यत्र सकारः अन्ते अस्ति अथवा मकारः अन्ते अस्ति तत्र न विभक्तौ स्तुस्माः इति निषेधस्य सत्वात् इत्संज्ञा न भवति। हलन्त्यम् इति सूत्रं न प्रवर्तते। एतेषां तिङ् प्रत्ययानां परिवर्तनं कथं भवति इति दृष्टवन्तः। यदि अङ्गम् अदन्तम् अस्ति, ह्रस्व अकारान्तम् अस्ति, तर्हि ति तः अन्ति सि थः थ मि वः मः इति परस्मैपदप्रत्ययाः भवन्ति। कथं? ति सि मि किमपि नास्ति, इत्संज्ञा लोपः तावदेव। तस् थस् वस् मस् चतुर्षु अपि ससजुषोरुः इति ऋत्वं खरवसानयोर्विसर्जनीयः। झि प्रत्ययः तत्र झोन्तः इत्यनेन प्रत्ययस्य अन्त्, झकारस्य अन्त् इति आदेशः अन्ति इति भवति। आत्मनेपदे ते इते अन्ते से इथे द्वे ए वहे महे इति प्रत्ययाः। तत्र सर्वत्र
टित आत्मनेपदानां टेरे इत्यनेन प्रत्ययस्य टि भागस्य एकारादेशः भवति. सो त ते आताम् आते झ झ इत्यत्र झोन्तः इति कृते अन्त एत्वे कृते अन्ते आथाम् आथे ध्वं ध्वे इ ए इकारस्य इ इति प्रत्ययः स एव टिसंज्ञकः तस्य ए वहि वहे महि महे एवं सर्वत्र भवति. केवलं मध्यमपुरुषे एकवचने धासस्से इति सूत्रेण पूर्णस्य प्रत्ययस्य से इति आदेशः भवति इति प्रथमं. द्वितीयं यत्र अङ्गम् अदन्तमस्ति अत्र आते आथे इति प्रत्ययद्वये आतोङितः इति सूत्रेण इयादेशः भवति. अदन्तादङ्गात् परस्य ङित् सम्बन्धिनः आकारस्य इयादेशः स्यात् इति सूत्रार्थः. तत् सार्वधातुकम् अपित् इत्यनेन ङिद्वद्भावः. अतः इय् इति आदेशः तस्य यकारस्य लोपो व्योर्वलि इत्यनेन लोपे इते इथे ते इते अन्ते से इथे द्वे ए वहे महे इति प्रत्ययाः. यदि अङ्गम् अनदन्तम् अस्ति तत्र किं भवति? आते आथे आतोङितः इत्यनेन इयादेशः न भवति. कुतो न भवति? अदन्तम् अङ्गं नास्ति. तत्र अदन्तम् अङ्गं निमित्तं भवति. अदन्त अङ्ग अभावात् इयादेशः न भवति इति एकं. बहुवचने झ प्रत्ययस्य अन्तादेशं बाधित्वा आत्मनेपदेषु अनतः इति सूत्रेण अदादेशः भवति. अत् इति आदेशः. अतः अते ते आते अते से आथे द्वे ए वहे महे इति आत्मनेपदप्रत्ययाः. परस्मैपदप्रत्ययेषु भेदः नास्ति. अदन्तं वा अनदन्तं वा प्रत्ययस्य रूपं समानम्. अभ्यस्तम् अङ्गं भवति चेत् आत्मनेपदे यथा अनदन्तं तथैव भेदः नास्ति. परस्मैपदे तु बहुवचने अदभ्यस्ताद् इति सूत्रेण अदादेशः. अतः तीतः अति सीतः थ मीवः मः इति प्रत्ययाः भवन्ति. एतावत् पर्यन्तं कश्चित् सन्देहः? केऽपि प्रश्नाः सन्ति वा? नास्ति? अस्तु, तर्हि अग्रे गच्छामः. अद्य अदन्त अङ्गानि सन्ति, तेषां प्रत्ययाः सन्ति. अङ्गं सिद्धं प्रत्ययः सिद्धः, तेषां योजनं कुर्मः. तत्र किं भवति इति पश्यामः. तत्र यत्र अदन्तमङ्गं लट्लकार प्रत्ययः अस्ति तत्र अङ्गकार्यम् इति एकमेव भवति. अतो दीर्घो यञि. तत्र अङ्गस्य प्रत्ययस्य च योजने द्वेधा कार्याणि भवितुम् अर्हन्ति. एकं भवति अङ्गकार्यम्, अपरं भवति सन्धिकार्यम्. अङ्गकार्यम् इत्युक्ते अङ्गस्य इति अधिकारः वर्तते अष्टाध्याय्यां. सो बहु मुख्यः अधिकारः. It's one of the most important adhikaras of the अष्टाध्यायी. षष्ठाध्याये चतुर्थपादे प्रथमं सूत्रमस्ति अङ्गस्य इति. ततः आरभ्य सप्तमाध्यायस्य समाप्तिपर्यन्तं षष्ठाध्यायस्य चतुर्थः पादः पूर्णः सप्तमाध्यायः. सो 6, 4, 7, 1, 7, 2, 7, 3, 7, 4 एवं पञ्च पादाः सन्ति. तेषु विहितानि कार्याणि अङ्गकार्याणि इति उच्यन्ते. सो इफ् वी गो टु 6, 4, 1. सो अङ्गस्य इति सूत्रं. सो अधिकारसूत्रम्. अत्र आरभ्य सप्तमाध्याय परिसमाप्तेः सप्तमाध्यायस्य समाप्तिपर्यन्तम् अङ्गाधिकारः अस्ति. तत्र किमुच्यते इत्युक्ते अङ्गस्य कार्यं भवति अथवा अङ्गात् परस्य प्रत्ययस्य कार्यं भवति. अङ्गं नाम किम्? अङ्गम् इति संज्ञा. यस्मात् प्रत्ययविधिः तदादि प्रत्ययेऽङ्गम् इति अङ्गसंज्ञा विधायकं सूत्रम्. एतदपि बहु मुख्यम्. यस्मात् प्रत्ययविधिः तदादि प्रत्यये अङ्गम्. अङ्गम् इति संज्ञा. किम् अङ्गम्? यस्मात् प्रत्ययविधिः.
यस्मात् शब्दात् प्रत्ययस्य विधानं क्रियते। यथा भू इति धातुः अस्ति, भू धातोः लट्लकारः भवति, अथवा धातोः लकारस्य स्थाने तिप् प्रत्ययः भवति। सो यस्मात् प्रत्ययविधिः भू इति धातोः प्रत्ययविधिः। तदादि भू इति आरभ्य प्रत्यये परे, सो यावत् पर्यन्तं सः प्रत्ययः प्राप्यते तत् पर्यन्तमपि अङ्गम् इति संज्ञा भवति। कस्य अङ्गं? तस्य प्रत्ययस्य अङ्गम्। उदाहरणम् अत्र पठ शप् तिप् इत्यस्ति। किमस्ति? आदौ पठ धातोः लकारः लट्लकारः, लकारस्य स्थाने तिप् इति प्रत्ययः क्रियते। तदनन्तरं कर्तरि शप् इत्यनेन धातोः शप् प्रत्ययः क्रियते। अत्र शप् प्रत्ययः अपि धातोः विधीयते, तिप् प्रत्ययः अपि धातोः विधीयते। शप् प्रत्ययस्य अङ्गं किं? यस्मात् प्रत्ययविधिः। यस्मात् शब्दात् सः प्रत्ययः विहितः। पठ इति धातोः शप् इति प्रत्ययः विहितः। तस्मिन् प्रत्यये परे, शप् प्रत्यये परे पठ इति शपः अङ्गम्। सो शप् प्रत्ययस्य अङ्गं पठ। सो सामान्यतः वदामः चेत् यस्मात् प्रत्ययं कुर्मः तद् अङ्गं भवति। सो दट् पार्टिकल टू विच वी add a pratyaya is called the anga. किन्तु न केवलं तत्, इदानीं तिप् प्रत्ययः अपि केवलं धातोरेव क्रियते, किन्तु तिप् प्रत्ययस्य अङ्गं किं भवति? पठ प्लस् शप्। प्रत्ययः यस्मात् विधीयते तदादि शब्दस्वरूपं पठ धातोः आरभ्य तिप् प्रत्ययपर्यन्तं मध्ये अन्यत् किमपि अस्ति चेत् तदपि अङ्गे अन्तर्भवति। अतः शप् प्रत्ययस्य अङ्गं पठ इति धातुः, तिप् प्रत्ययस्य अङ्गं पठ प्लस् शप्, शपा सहितः पठ धातुः तिप् प्रत्ययस्य अङ्गम्। एतदेव अस्माभिः कृतं, right? So what we did in the first step, धातोः विकरणस्य योजनं। धातोः विकरणस्य योजनेन किं सिद्ध्यति? तिप् तिङ् प्रत्ययस्य अङ्गं सिद्ध्यति। सो भवति, तत्र तिप् प्रत्ययस्य अङ्गम् अस्ति भू प्लस् शप्। दिव्य, तत्र तिप् प्रत्ययस्य अङ्गम् अस्ति दिव् धातुः प्लस् श्यन् प्रत्ययः। एवं च एतद् अङ्गं भवति। अङ्गस्य अङ्गकार्याणि भवन्ति। सो अङ्गस्य परिवर्तनं भवितुमर्हति, अथवा अङ्गाद् विहितस्य प्रत्ययस्य परिवर्तनं तत्र अङ्गाधिकारे भवति। अतः अङ्गकार्यम् इत्युक्ते अङ्गस्य विहितं कार्यम्। द्वितीयमस्ति सन्धिकार्यं। सामान्यतः अङ्गस्य अन्ते इदानीं भव इत्यत्र अकारः अस्ति, अग्रे अन्ति इत्यत्रापि अकारः अस्ति, अ प्लस् अ, तत्र सन्धिकार्यं भवति। कः भेदः? अङ्गकार्यम् अङ्गस्य इति अधिकारे विहितं, प्रत्यये परे अङ्गस्य कार्यं भवति। सन्धिकार्यं तु यत्र कुत्रापि भवति, केवलम् अ प्लस् अ अस्ति चेदपि सन्धिकार्यं भवितुमर्हति, एतादृशस्थले अपि सन्धिकार्यं भवितुमर्हति। नियमः अस्ति वार्णात् आङ्गं बलीयः। वार्णं वर्णसम्बन्धी कार्यं यथा सन्धिकार्यं, तदपेक्षया अङ्गकार्यं बलवद् भवति। अतः आदौ अङ्गकार्यम् एव करणीयम्। अङ्गकार्यं कृत्वा तदनन्तरं यत्र सम्भवः अस्ति तत्र सन्धिकार्यं करणीयम्। एवम् अङ्गस्य प्रत्ययस्य च योजने द्विविधं कार्यं भवितुम् अर्हति, अङ्गकार्यं सन्धिकार्यम्। इदानीम् अङ्गम् अदन्तमस्ति, लट्लकारस्य प्रत्ययः अस्ति चेत् अत्र एकमेव अङ्गकार्यं भवति, परस्मैपदे विशिष्य। तत्तु न, उभयत्रापि अङ्गकार्यं तु एकमेव। अतो दीर्घो यञि इति सूत्रम्। सो as you can see 7-3 अङ्गाधिकारे इदं सूत्रमस्ति। अतः, अत् ह्रस्व अकारः, अतः इति अङ्गस्य विशेषणम्। अतः अदन्तस्य अङ्गस्य, सो अतः अङ्गस्य
अदन्तस्य अङ्गस्य यञि सार्वधातुके यञि इति सार्वधातुके इत्यस्य विशेषणं सार्वधातुके परे सार्वधातुकप्रत्यये परे अदन्तस्य अङ्गस्य सार्वधातुके प्रत्यये परे कीदृशः सार्वधातुकप्रत्ययः यञि इति विशेषणम् अस्ति तत्र यस्मिन् विधिः तदादौ अल्ग्रहणे इति परिभाषा विद्यते सामान्यतः यत्र विशेषणं विशेष्यम् अस्ति तत्र वयं येन विधिस्तदन्तस्य इत्यनेन तदन्तस्य इति वदामः यथा अतः अङ्गस्य इत्युक्ते अदन्तस्य अङ्गस्य इति भवति किन्तु यदि सप्तम्यन्तस्य विशेषणम् अस्ति तदपि कीदृशं विशेषणं वर्णरूपम् अल् एकं वर्णं स्वीकृत्य विशेषणं क्रियते तत्र तदादिग्रहणं भवति इत्युक्ते यण्यादौ सार्वधातुके परे so when an adanta anga is followed by a sarvadhatuka pratyaya beginning with yany letter yany iti pratyaharah hayavarat ityatra यकारः अस्ति हयवरट् लण् न्यामाङाणानं झभन्य झभन्य इत्यत्र ञकारपर्यन्तं यञ् इति प्रत्याहारः सो यण्यादौ सार्वधातुके परे इफ एन अदन्त अंग is followed by a यण्यादि सार्वधातुक प्रत्यय तत्र किं भवति दीर्घः अंगस्य दीर्घादेशः भवति अंगम तु अदन्तम् अस्ति ह्रस्वाकारः अस्ति ह्रस्वाकारस्य दीर्घः अकारः आदेशः भवति सो ययादि सार्वधातुक प्रत्यये परे अदन्तस्य अंगस्य यः अन्तिमवर्णः अकारः तस्य दीर्घादेशः भवति सार्वधातुकं नाम किं तिङ् षित् सार्वधातुकं सर्वे तिङ् प्रत्ययाः षित् प्रत्ययाः इदानीं तु वयं तिङ् प्रत्ययानां विषये वदामः अतः अत्र सार्वधातुक प्रत्ययाः सन्ति तत्र आदौ यञ् वर्णः अस्ति चेत् तत्र दीर्घः भवति अदन्तस्य अङ्गस्य दीर्घः ययादौ सार्वधातुके परे इति सूत्रार्थः कुत्र भवति इति अग्रे पश्यामः एतदेकम् अङ्गकार्यं भवितुम् अर्हति पुनः सन्धिकार्याणि सन्ति तत्र बहु मुख्यम् अस्ति अतो गुणे एतत्तु ज्ञातव्यं सामान्यतः वयं सन्धिषु एतत् सूत्रं न पठामः यतोहि इदम् अपदान्तात् एव प्रवर्तते पदान्तं नास्ति चेदेव अतो गुणे इति भवति वयं प्राथमिकस्तरे यदा पठामः सामान्यतः पदान्ते यः सन्धिः तस्यैव अध्ययनं क्रियते अतो गुणे इति सवर्णदीर्घसन्धेः वृद्धिसन्धेः च अपवादः किमुच्यते अतः इति पञ्चमी गुणे इति सप्तमी एकः पूर्वपरयोः इति अधिकारः सो ह्रस्व अकारात् कीदृश ह्रस्व अकारात् अपदान्तात् उस्यपदान्तात् इति पूर्वं सूत्रं सो अपदान्तात् ह्रस्व अकारात् गुणे परे गुणः अदेङ् गुणः अ ए ओ त्रयाणां वर्णानां गुणसंज्ञा अस्ति एवम् अपदान्तः ह्रस्व अकारः तस्मात् गुणः परतः भवति चेत् पररूपं भवति सो अ प्लस a plus o in between a word when you are deriving a shabda all tingantam padamasti so tingantasya madhye apadantatvam eva bhavati you will not have padanta in between a tinganta so it is always apadanta for this course whatever we study the karyas are apadanta so a plus a should normally be akasavarne dirghah किन्तु सः अपदान्ते अस्ति चेत् पररूपं भवति पररूपम् इत्युक्ते अ प्लस अ इज अ पठन्ति पठन्ति न तु पठान्ति
सो यत्र यत्र अपदान्ते ह्रस्व अकारः अग्रेपि ह्रस्व अकारः अस्ति तत्र पररूपम् अकारः भवति। एवमेव अ प्लस ए पररूपम् एकारः एव भवति वृद्धिं बाधित्वा। अ प्लस ओ ओकारः एव भवति वृद्धिं बाधित्वा। एतत्तु अपदान्ते एव। सो अपदान्त अकारात् गुणे परे पूर्वपरयोः एकः पररूप एकादेशः भवति। सो पठ इति अङ्गम्। सो पठ अन्ति पठन्ति तत्र पररूपम् अस्ति। एवं वन्द ए अ प्लस ए वन्दे न तु वन्दै। अ प्लस ए अपदान्ताकारस्य एकारे परे पररूपं भवति। अवगतम्? तर्हि अतो गुणे अपदान्तादकारात् गुणे परतः पररूपम् इति एकः सन्धिः। आद् गुणः गुणसन्धिः प्रायः सर्वे जानन्त्येव। अवर्णात् अचिपरे गुणः इति सामान्यतः उच्यते। तत्र वस्तुतः इकि परे एव गुणः। इ उ ऋ एतेषु परेषु एव गुणः। यतोहि अवर्णाद् अवर्णे परे सवर्णदीर्घः, अवर्णात् एचि परे वृद्धिः गुणस्य अपवादः। सो इफेक्टिवली गुण इज अ प्लस इक् इ उ ऋ। सो अत्र वयम् अदन्तमङ्गम् अकारः अस्ति, अग्रे ह्रस्व अकारः एकारः ओकारो वा अस्ति चेत् पररूपं भवति। इक् वर्णः अस्ति चेत् आद्गुणः इत्यनेन गुणः भवति। अत्र कश्चित् प्रश्नः, इस् दिस् सूत्र अप्लिकेबल ओन्ली टु तिङन्तास्? I assume you are talking about ato gune. No, sarvatra bhavati. Wherever you go, if you have in between a word apadanta, you have hrasva akara, ato gune applies everywhere. There is no restriction. But you will not meet it unless you are doing subanta nishpatti or tinganta nishpatti, because everywhere else we are dealing with padas. So subantanam nishpattau tingantanam nishpattau eva asya sutrasya prasaktihi. तत्रापि तिङन्तेषु आधिक्येन दृश्यते इति सत्यं, but the sutra is not restricted to that. अन्ये केऽपि प्रश्नाः सन्ति? त्रयमपि बहु मुख्यं सूत्रं भवति, सम्यक् अवगन्तव्यं कुत्र कुत्र भवति इति। केऽपि प्रश्नाः सन्ति वा? तर्हि इदानीम् अस्माकं लट्लकारप्रत्ययेषु कुत्र कुत्र एतेषां सूत्राणां प्रसक्तिः इति पश्यामः। अत्र अतो दीर्घो यञि. So the pink colored, किम् अपेक्षितं तस्य? अदन्तमङ्गं तु सर्वत्र अस्ति। ययादौ सार्वधातुके यन्य यवरल न्यामाङाण झभ. सो अत्र वस्तुतः मकारः वकारः एव अस्ति तिङन्तेषु। सो मी वह मह परस्मैपदे उत्तमपुरुषे त्रयः अपि प्रत्ययाः ययादि। सो भव मी भवामि, भव वह भवावह, भव मह भवामः। त्रिषु अपि स्थलेषु अतो दीर्घो यञि इत्यनेन दीर्घः भवति। आत्मनेपदे वहे महे उभयमपि यञादि सार्वधातुकमस्ति, अतः वन्दावहे वन्दामहे दीर्घः भवति। अन्यत्र कुत्रापि ययादित्वं नास्ति। ध is excluded, it is only till झभन्य. घढधष् is not included in यञ्, अतः द्वे नास्ति। ते से अजादि अन्यत्र कुत्रापि ययादित्वं नास्ति। परस्मैपदे त्रिषु अपि उत्तमपुरुषप्रत्ययेषु आत्मनेपदे वहे महे द्विवचन बहुवचनयोः अतो दीर्घो यञि इत्यनेन अङ्गस्य दीर्घः भवति। अतो गुणे कुत्र भवति? अपदान्तः अकारः सर्वत्र अस्ति, गुणे परतः गुणः ह्रस्व अकारः एकारः ओकारः। ओकारः न भवति, ह्रस्व अकारः उभयत्रापि अन्ति अन्ते। सो भव अन्ति भवन्ति, वन्द अन्ते वन्दन्ते, उभयत्रापि पररूपम् अकारः। एवम् एकारः वन्द ए वन्दे। सो त्रिषु स्थलेषु
अतो गुणे इत्यनेन पररूपं भवति। ततः आद्गुणः, सो आद्गुणः इकारः अस्ति। आतोङ्गितः इत्यनेन इयादेशः कृतः, अतः तत्र इकारः इते इथे, सो वन्द इते वन्देते, वन्द इथे वन्देथे। आद्गुणः इत्यनेन गुणः एकारः भवति, अन्यत्र किमपि न भवति। यु जस्ट टेक द अंग जॉइन द प्रत्यय रूपं सिद्धम्। अतः इदानीम् एकैकं धातुं स्वीकृत्य पश्यामः। अस्माकं चत्वारः गणाः, अतः 8 धातवः सन्ति। आदौ भव इति प्रथमः धातुः अदन्तः, सो भवति भवति, भवतः भवतः, भव अन्ति, अतो गुणे इति पररूपं भवन्ति, भवसि भवथः भवथ, भवमि, अतो दीर्घो यङि इति दीर्घः, सो भवामि भवावः भवामः। त्रिषु स्थलेषु अपि अतो दीर्घो यङि। आत्मनेपदे किं भवति? एध धातुः आत्मनेपदी अस्ति। भूधातुः केवलं परस्मैपदी, एध धातुः केवलम् आत्मनेपदी। सो एध ते एधते, एध इते, आद्गुणः इति गुणे एधेते, एध अन्ते, अतो गुणे इति पररूपम् एधन्ते, एधसे एधेथे, गुणः एधध्वे, एधे पररूपम् एधावहे, अतो दीर्घो यङि इति दीर्घः एधामहे, तत्रापि दीर्घः। अन्य धातून् पश्यामः। अदन्ताङ्गे दीव्य, कोऽपि वक्तुमिच्छति? जस्ट टेक द धातु, यत्र विशिष्टसूत्रम् अस्ति सूत्रम् उक्त्वा किं रूपम् इति वक्तव्यम्। वक्तुमिच्छन्ति चेत् हस्तमुन्नयन्तु। उषा भगिनी। हाँ भगिनी, नमस्ते। दीव्यति दीव्यतः दीव्यन्ति, अत्र सूत्रम् अतो गुणे, अतो गुणे इति। दीव्यसि दीव्यथः दीव्यथ, तत्र किमपि नास्ति। दीव्याम् एतद् अतो दीर्घो यै, दीव्याम् दीव्यावः अतो दीर्घो यै, दीव्यामः अत्रापि अतो दीर्घो यै इति दीर्घः। सम्यक्, धन्यवादाः। अग्रिमः धातुः सीव्य इति अङ्गम्। सिव् श्यन् हलिच इत्यनेन दीर्घे सीव्य। अन्ये केऽपि वक्तव्यं, पुनः पुनः उच्चारणेनैव सूत्राणि स्मर्यन्ते। श्रीलक्ष्मी भगिनी। सीव्यति सीव्यतः सीव्यन्ति अतो गुणे, सीव्यसि सीव्यथः सीव्यथ, सीव्यामि अतो ययि अतो दीर्घो ययि, सीव्यावः अतो दीर्घो ययि, सीव्यामः इत्यत्रापि अतो दीर्घो ययि। सम्यक्। सो एवं दिवादिगणे द्वौ अपि धातु परस्मैपदिनौ, अतः परस्मैपदप्रत्ययाः एव भवन्ति। अग्रे तुदादिगणः, तत्र तुद इति उभयपदी धातुः अस्ति, अतः परस्मैपदरूपाणि अपि भवन्ति, आत्मनेपदरूपाणि अपि भवन्ति। प्रिया भगिनी। नमस्ते। तुदति तुदतः तुदन्ति अतो गुणे, तुदसि तुदथः तुदथ, तुदामि अतो दीर्घो यङि, तुदावः अतो दीर्घो यङि, तुदामः अतो दीर्घो यङि। आत्मनेपदे तुदते
तुदेते आद्गुणः तुदन्ते अतो गुणे तुदसे तुदेते आद्गुणः तुदद्वे तुदे अतो गुणे तुदावहे अतो दीर्घो यङि तुदामहे अतो दीर्घो यङि. सम्यक्. ओके, सो एवं नुद धातुः अपि उभयपदी अस्ति, अतः परस्मैपदरूपाणि आत्मनेपदरूपाणि उभयं भवति. भुवनेश्वरी भगिनी. नमः सर्वेभ्यः. Can you hear, ma'am? श्रूयते. वदतु. नुदति नुदतः नुदन्ति अतो गुणे नुदसि नुदथः नुदथ नुदामि अतो दीर्घो यङि नुदावः नुदामः अतो दीर्घो यङि. आत्मनेपदं नुदते नुदेते अतो आत्मगुणः नुदन्ते नुदसे नुदे नुदथे नुदन्ते सूत्रं अतो आत् गुणः न अतो न अतो गुण अतो गुणे अतो गुणे नुदसे नुदे नुदथे नुदइते नुदेथे is आत् गुणः नुदद्वे किमपि न सूत्रं नुदे अतो गुणे नुदावहे दीर्घ यङि अतो दीर्घो नुदामहे अतो दीर्घो यङि. सम्यक्. Sorry, I made mistakes. No, तदर्थमेव अयम् अभ्यासः क्रियते चेदेव. प्रथमवारं स्मर्तव्यं चेत् पुनः पुनः श्रूयते उच्यते चेदेव स्मर्यते. तदर्थमेव मया इदानीम् एकस्य धातोः प्रदर्श्य अग्रे गन्तुं शक्यं, किन्तु एवमेव अभ्यासः क्रियते चेदेव मनसि तिष्ठति. चिन्ता मास्तु, दोषः भवति चेत् कोऽपि क्लेशः नास्ति, भवति तदा एव ज्ञायते. अन्तिमः चुरादिगणः. तत्र चोरय, तत्रापि निजन्तः उभयपदी. सो चोरय इति धातुः. अन्ये केऽपि वक्तुमिच्छन्ति? सूत्रस्य उच्चारणेन पुण्यमपि भवति, छन्दोवत् सूत्राणि भवन्ति इत्युच्यते. अतः रमा भगिनी. चोरयति चोरयतः चोरयन्ति अतो गुणे चोरयसि चोरयतः चोरयथ चोरयामि अतो दीर्घो यङि चोरयावः चोरयामः द्वयपि अतो दीर्घो यङि. आत्मनेपदे चोरयते चोरयेते आद्गुणः चोरयन्ते अतो गुणे चोरयसे चोरयेते आद्गुणः चोरयद्वे चोरये अतो गुणे चोरयावहे अतो दीर्घो यङि चोरयामहे अतो दीर्घो यङि. सम्यक्, धन्यवादाः. अन्तिमः अदन्त अङ्गयुक्तः चिन्तय. चिति स्मृत्यां धातुः इदित्वात् इदितोनुं धातोः इति नुमागमः. सो चिन्त् णिच् चिन्ति शपि कृते
चिन्ते अचिन्तय. ओके, सो चिन्तय इति अङ्गं. पर्वतवर्धिनी भगिनी, भगिनी न श्रूयते. पर्वतवर्धिनी भगिनी, प्रायः मैक्रोफोन् परीक्षणीयं स्यात्, किमपि न श्रूयते. शुभा भगिनी. हेलो मैम. चिन्तयति, चिन्तयतः, चिन्तयन्ति अतो गुणे. चिन्तयसि, चिन्तयथः, चिन्तयथ, चिन्तयामि, चिन्तयावः, चिन्तयामः इस् अतो दीर्घो ययि. चिन्तयते, चिन्तयेते इस् आद्गुणः. चिन्तयन्ते इस् अतो गुणे. चिन्तयेसे, चिन्तयसे, चिन्तयेते इस् आद्गुणः. चिन्तयत्वे, चिन्तये इस् अतो गुणे. चिन्तयावहे, चिन्तयामहे इस् अतो दीर्घो ययि. सम्यक्. सो एवञ्च तत्र प्रकृति प्रत्यय अथवा अङ्गस्य प्रत्ययस्य योजने त्रीणि एव कार्याणि अदन्तम् अङ्गं चेत्. सो अतो दीर्घो यञि इत्यनेन दीर्घः, अतो गुणे इत्यनेन पररूपं कृपया स्मरन्तु. तत् कदाचित् भ्रमः भवति. अतो गुणे, सूत्रे गुणे इत्यस्ति, किन्तु गुणे परतः किं भवति? पररूपं भवति. आद्गुणः इत्यनेन तु गुणः भवति. केऽपि प्रश्नाः सन्ति वा एतावता? अत्र एकः अस्ति, यत्र अङ्गस्य परिवर्तनं भवति तत् अङ्गकार्यं वा इति. न, अङ्गकार्यम् इत्युक्ते अङ्गस्य इत्यधिकारे यद्विहितं कार्यं तद् अङ्गकार्यम् इति सामान्यतः. सो फ्रम् 641 till 74, the last sutra, whatever is given in that adhikara is angakarya, किन्तु अङ्गस्य भवति इति सामान्यतः, अथवा अङ्गनिमित्तं कार्यं भवति. अन्ये केऽपि प्रश्नाः सन्ति वा? इदानीम् अस्माभिः अधीतम् इत्युक्ते गणस्य विकरणप्रत्ययस्य धातोः योजनं कथं भवति, प्रत्ययस्य परिवर्तनं कथं भवति, एवम् अङ्गप्रत्यययोः योजनं कथं भवति इति ज्ञातं. यथा मया प्रथमवर्गे उक्तं, तत्र it's like preparing the different components separately. So we have prepared the tires, the body of the car, the steering. Now comes the assembly. Vastutah prakriya lekhanam. यथा इदानीं भूधातोः लट्लकारे बहुवचने किं रूपं भवति? प्रक्रियां लिखत, अथवा भवन्ति प्रक्रियां प्रदर्शयत. भू प्लस झी प्रक्रियां प्रदर्शयत. स एव प्रश्नः भवति. परीक्षायामपि अन्यत्रापि प्रक्रिया ज्ञायते इत्युक्ते क्रमशः प्रक्रिया लेखनीया इत्येव. तत्र केन क्रमेण लेखनीयं? यू कैनॉट जस्ट रैंडमली डू स्टफ. तत्र कश्चित् क्रमः अस्ति, तेनैव क्रमेण गन्तव्यं भवति, तदा एव शुद्धं रूपं सिद्ध्यति. तत्र भवति इति बहु सरलं स्यात्. कदाचित् तिङन्ते लिट्लकारे you will have like some 20 steps in the prakriya. केन क्रमेण प्रक्रिया लेखनीया इत्यपि ज्ञातव्यं, तदा एव सम्यक् लेखितुं शक्यते. तत्र एवं क्रमः भवति. सो देयर आर स्टेप्स. सो किं किं भवति? आदौ प्रथमं किं भवति? मूलधातुः ज्ञातव्यः, लेखनीयः. धातुपाठे यथा अस्ति तस्य ज्ञानं. प्रक्रियायां सर्वं लेखनीयम् इति नास्ति, किन्तु भू सत्तायाम् इति धातुः भ्वादिगणः परस्मैपदी सेट् इति भवेत्. यथा एकम् उदाहरणम् अत्र पश्यामः. नीय प्रापणे इति धातुः अस्ति, भ्वादिः उभयपदी अनिट्. धातुपाठाधारेण मूलधातुः ज्ञातव्यः, नो चेत् तत्र कः प्रत्ययः इत्येव न जानीमः. यदि पदं न ज्ञायते, सेट् अनिट् न ज्ञायते, तर्हि रूपनिष्पत्तिः न शक्यते. So from the dhatu patha we always need to get all this information. Purnaha dhatuhu, aupadeshikaha dhatuhu, tasya arthaha,
Ganaha padam it. This is minimum. We get it out of the dhatu patha. Tataha kim kriyate? Itsamya lopaha. Dhatoho ye itsamyaka varnaha tesham lopaha karaniyah. Tatra sutratrayam dhatoho itsamnyayam bhavati. Upadeshe ajanunasika it halantyam adir nyetudavaha. Iti tribhihi sutraihi dhatushu itsamnya bhavati. Ira itsamnya vacha iti vartikamapi asti irit dhatavah chet. Evam tatra itsamnya कथं किं भवति इत्संज्ञा लोपानन्तरं किं भवति यथा णीञ् इत्यत्र ण्यकारः हलन्त्यम् इत्यनेन इत्संज्ञां प्राप्नोति णी इति धातुः शिष्यते सो द सेकेंड स्टेप इज इत्संज्ञा इत्संज्ञकवर्णस्य लोपः तदनन्तरं किं कर्तव्यं प्राकृतिकं कार्यम् अथवा अनैमित्तिकं कार्यं प्रत्ययम् अनपेक्ष्य यत् कार्यं भवति यथा नो नः आदौ नकारः अस्ति चेत् तस्य नकारः तत्र निमित्तं नापेक्ष्यते तादृशानि त्रीणि कार्याणि सन्ति सत्वं नत्वं नुमागमः सत्वम् इत्युक्ते धात्वादेश सः मूर्धन्य षकारः अस्ति चेत् तस्य स्थाने सकारः नत्वं णकारः अस्ति चेत् तस्य नकारः नुमागमः यदि धातुः इदित् अस्ति तर्हि नुमागमः तत्र किमपि कार्यं शक्यते चेत् तत् कर्तव्यम् in all this these are the possible steps if that step is not applicable we skip it and move to the next step यथा भू धातुः अस्ति इत्संज्ञा एव नास्ति तर्हि अग्रे पश्यामः प्राकृतिकं कार्यमपि नास्ति तर्हि अग्रे गच्छामः but we have to check each step and make sure we are doing it if it is applicable so अत्र णी इत्यत्र नी इति भवति णोनः इति सूत्रेण तदेव अग्रिमं स्टेप अतः प्रथमं नी प्रापणे इति धातुः ततः हलन्त्यं तस्य लोपः णी ततः णोनः नी अग्रे लकारस्य योजनम् इदानीं धातोः परिवर्तितं रूपं सिद्धं ततः लकारः योजनीयः सार्वधातुकः अथवा अर्धधातुकः यः कोऽपि लकार विधायकानि सूत्राणि दृष्टानि अतः नी ल कः लकारः लङ् लकारः सो सामान्यतः अस्माभिः लकारः कोऽपि प्रत्ययः विधीयते तदनन्तरं तस्य इत्संज्ञा so you have to do it in two steps आदौ नी लङ् तत्र सूत्रं भवति अनद्यतने लङ् झटिति तत्र इत्संज्ञकवर्णाः सो हलन्त्यं उपदेशे अजनुनासिक इति तस्य लोपः तदा ल केवलं लकारः शिष्यते तदनन्तरम् अडागमः अथवा आडागमः अग्रे वयं यदा लङ्लकारं पठामः तदा पश्यामः लङ्लकारे लुङ्लकारे लृङ्लकारे त्रिषु लकारेषु धातोः अडागमः भवति स च अडागमः लावस्थायां भवति इति अस्माकं सिद्धान्तः अतः लङ्लकारः चेत् झटिति तत्र अकारस्य आगमः लुङ् लङ् लृङ् लकारेषु अडागमः भवति सो अ नी अट् इत्युक्ते अकारागमः सः टित् आगमः अस्ति अतः धातोः आदौ भवति सर्वे जानीमः अपठत् अगच्छत् सर्वत्र यः अ इति अस्ति स एव अडागमः सो तत् अत्र करणीयं सो अ नी ल इदानीं लकारस्य स्थाने तिबादयः प्रत्ययः लस्य इति अधिकारे तिप्तस्झि सिप्तस्थम् इब्वस्मस् इति सूत्रेण किं पदं कः पुरुषः किं वचनम् इति चिन्तनीयम् यतोहि नी धातुः उभयपदी अस्ति तत्र यद् विवक्ष्यते तत् उदाहरणार्थं झि परस्मैपदे प्रथमपुरुषे बहुवचनं चेत् झि इति प्रत्ययं कुर्मः सो अत्र अ नी झि तिप्तस्झि इति सूत्रम् तदनन्तरं किं क्रियते विकरणप्रत्ययः तिङ् प्रत्ययं कृत्वा अनन्तरम् एव करणीयः अस्माभिः आदौ नी प्लस् शप् कृतं किन्तु आदौ तत् न भवति किमर्थं कर्तरि शप्
कर्तर्थे सार्वधातुके परे धातोः शप् भवति. सो आदौ तिङ् प्रत्ययः तदनन्तरमेव विकरणप्रत्ययः भवति. सो अत्र इदानीं गणनिमित्तः सार्वधातुकलकारः चेत् गणनिमित्तः भवति. आर्धधातुकलकारेषु लकारनिमित्तः विकरणः भवति. अत्र कर्तव्यम्. सो अ नि शप् झि कर्तरि शप् इत्यनेन शप् भवति. तत्र लशक्वतद्धिते हलन्त्यम् अ इति शिष्यते. तदनन्तरं विकरणनिमित्तम् अङ्गकार्यं सन्धिः. So this is the first step which we actually did, joining the dhatu and the vikarana pratyaya. Tatah purvam etavat karaniyam. So we have to do all this and then get into that step. So now we have ni and a. So tatra kim bhavati? Sarvadhatuka ardhadhatukayoho ityanena gunah bhavati. Tat angakaryam. A plus a aya iti echo ayavayavaha ityanena sandhihi. So we are joining the dhatu with the vikarana. Either angakarya or sandhi can be done. So a naya jhi iti asti. Idanim pratyaya nirmanam. Pratyayasya parivartanam kim bhavati? Jhi jhontah ityanena antadeshah bhavati. Tatra langlakare ikarasya lopaha api bhavati. Latlakare anti iti bhavati. Langlakare ikarasya lopartham sutram asti. So you get ant. Pratyayasya parivartanam kritam. Ant. A naya ant. Idanim pratyaya nimittam angakaryam. Adyayat patitam. So naya ant kimapi angakaryam asti chet kartavyam. Atra angakaryam nasti. Tataha sandhikaryam shakyate chet. So naya ant. Apadanta dakarat gune parataha pararupam bhavati. So we get a nayant. Ante tripadi karyani. Prayah sarvaihi jnatam syat purvatra asiddham iti adhikarah asti. Tripadyam yani karyani tani sarvada ante karaniyani tripadi kramena karaniyani. Because it is asiddha to the earlier sutras, we have to always do tripadi karyas at the end in the order. Kani ityukte rutvam visargaha. Yadyapi vayam purvameva adhitavantaha. Taha, thaha ityadi. Sasajushoruhu is 8 to 66. Kharavasanayor visarjaniyaha is 8-3-15. Tripadi karyani santi. Ataha ante karaniyani. It is always, even though we studied there for the ease of learning, yada prakriya likhyate tada ante lekhaniyam. Especially rutvam visargaha, it is the last step. Ante lekhitum shakyate. Evameva shatvam kadachit bhavati, hnatvam bhavati. Atkupvangnam vyavayepi iti अष्टमाध्यायस्य चतुर्थपादे अस्ति. अतः त्रिपादी कार्याणि यत्र यत्र शक्यन्ते अन्ते करणीयानि. अत्र आनयन्त् इति स्थिते संयोगान्तस्य लोपः इति लोपः अस्ति. तकारस्य लोपः तच्च त्रिपादी कार्यम् अस्ति. अतः अन्ते क्रियते आनयन् इति रूपं भवति. नीधातोः लङ्लकारे प्रथमपुरुषे बहुवचने अनयत् अनयताम् अनयन्. तत्र अनेन क्रमेण करणीयम्. So this krama is very, very, very important. I suggest you either take a printout of this or write it. It is a good practice. Write it in bold letters in a chart paper and have it with you. Yatra yatra prakriya likhyate अनेन क्रमेण लिख्यते चेत् दोषः न भवति. इतोपि कानिचन उदाहरणानि पश्यामः. सो पठ धातुः अस्ति. पठ व्यक्तायां वाचि इति धातुः भ्वादिगणे परस्मैपदी सेट् अस्ति. अत्र कश्चित् प्रश्नः आसीत्, सेट् अनिट् इति कथं ज्ञायते इति. धातुपाठे भवति. सो इफ् यू लुक् एट् द धातुपाठ, अत्र पश्यन्ति चेत् प्रत्येकं धातोः इट्त्वम् अपि निर्दिश्यते. पुस्तकम् अस्ति चेत् तत्रापि भवति. अत्र अष्टाध्यायी.com मध्ये अपि धातुपाठः अस्ति.
तत्र सो भ्वादिः परस्मैपदी अकर्मकः सेट् सो अकर्मकः सकर्मकः इति सामान्यतः प्रयोगवेलायाम् उपयोगाय भवति रूपसिद्ध्यर्थं गणः आवश्यकः पदम् आवश्यकम् इट् सेट् वा अनिट् वा सो अत्र भवति सेट् अनिट् इत्यादि अत्र निर्दिश्यते सो पठ धातुः तत्र अकारस्य उपदेशे अजनुनासिक इति संज्ञा सो पठ इस् वाट् वी हाव् प्राकृतिकं कार्यं नास्ति लकारः लट् लकारः वर्तमाने लट् इत्यनेन लकारः अडागमः लट् लकारे न भवति सो लस्य तिप् तिप्तस्झि सिप्तस्थ मिब्वस्मस् इत्यनेन ति तिप् प्रत्ययः हलन्त्यम् इति पकारसेत् संज्ञायां ति ततः शप् विकरणः कर्तरि शप् तत्र इत्संज्ञा सो पठ अ ति तावदेव अन्यत् किमपि नास्ति देयर इज नथिंग एल्स अंगकार्यं नास्ति बिकॉज पठ इति गुणः न भवति इट इज नीदर इगन्त नॉर इगुपध सो गुणः नास्ति प्रत्ययस्य किमपि परिवर्तनं नास्ति अंगकार्यं सन्धिकार्यं किमपि नास्ति पठति इति सिद्धं तावदेव सो the point is it is not that you have to fill every step अनेन क्रमेण लेखनीयम् इत्येव सर्वं भवेत् इति नास्ति किन्तु यद्यद् भवति अनेन क्रमेण लेखनीयम् सो इतोपि उदाहरणानि सन्ति अनन्तरं पश्यन्तु इदानीं प्रक्रिया लेखनस्य क्रमः प्रक्रिया कथं लिख्यते अनेन क्रमेण लिख्यते how to actually write the प्रक्रिया भू सत्तायाम् इति धातुः सो ततः भू लट् सो भू अस्ति लट् इति लट् लकारः प्रत्ययः विधीयते तत्र कंसेषु within brackets we have to write the सूत्र वर्तमाने लट् सूत्र संख्या लिख्यते चेत् वरम् because as we keep writing especially if you write and practice you will become familiar with the numbers of some of the most important sutras अतः संख्या लिख्यते चेत् वरम् न लिख्यते चेत् चिन्ता नास्ति परीक्षायां संख्या लेखनीया इति नास्ति you won't lose marks for not writing the number but व्याकरण अध्ययने संख्या ज्ञानं किञ्चित् अस्ति चेत् बहु उपयोगाय भवति the moment you say 3 2 you should know that it is a pratyaya धातोः प्रत्ययः इति ज्ञायते so अध्यायः पादः भवति चेत् तत्र ज्ञायते okay so then it samnya so every step should have a single change okay you are only doing the modification you cannot club multiple karyas together ekaikashah karaniyam so it samnya तेषां लोपः सो यस्य यस्य इत्संज्ञा भवति तस्य लोपः इत्यनेन सर्वेषाम् इत्संज्ञकवर्णानां लोपः भवति सो इत्संज्ञा सूत्रं लेखनीयं तस्य लोपः लट् लट् इत्यत्र अकारस्य टकारस्य च इत्संज्ञा लोपः so there are three parts first thing is you are writing what is happening then the sutra then a line on what exactly you are doing using the sutra kevalam vartamane lat ityuchyate chet kim tena lat lakarasya pratyayah bhavati tatah lati itsamnya lopah kritah tadanantaram tip so lasya iti adhikare tiptasjhi ityanena prathama purushe ekavachane tip pratyayah kriyate ततः तत्र पुनः हलन्त्यम् इत्यनेन तिपि इत्संज्ञा लोपः ततः कर्तरि शप् इत्यनेन शप् विकरण प्रत्ययः भवति ततः लशक्वतद्धिते हलन्त्यं तस्य लोपः इत्यनेन शपि शकारस्य पकारस्य च लोपः इत्संज्ञा लोपः भू अ ति ततः गण विकरण निमित्तकम् अंगकार्यं सार्वधातुक अर्धधातुकयोः इत्यनेन धातोः गुणः क्रियते सो भो अ ति एचोऽयवायावः इत्यनेन ओकारस्य अवादेशः क्रियते सो भव अ ति भवति एवं क्रमशः लेखनीयम् सो धातुः अत्र इत्संज्ञा नास्ति धातोः इत्संज्ञा नास्ति प्राकृतिककार्यं नास्ति So we are jumping to the fourth step which is lakara.
अडागमः नास्ति, अतः तदनन्तरं तिप्रत्ययः विकरणप्रत्ययः विकरणनिमित्तम् अङ्गकार्यं सन्धिकार्यम्। अग्रे किमपि नास्ति, प्रत्ययस्य परिवर्तनं नास्ति, सन्धिकार्यं नास्ति, त्रिपादिकार्यं नास्ति। सो दिस् इस् द आर्डर्। अन्यदेकम् उदाहरणं दृष्ट्वा अद्य समापयामः। णुद प्रेरणे इति धातुः दृष्टः षष्ठगणे तुदादिगणे उभयपदी अयं धातुः अनिट्। सो आदौ किं क्रियते, धातोः इत्संज्ञा लोपः, ततः अत्र प्राकृतिककार्यम् अस्ति। णोनः इत्यनेन आदेः णकारस्य नकारः क्रियते, तदनन्तरं लकारः लट् लकारस्य प्रत्ययः नुद् लट्, तत्र इत्संज्ञा लोपः। एतत् स्मरन्तु, यत्र यत्र प्रत्ययः क्रियते झटिति इत्संज्ञा करणीया एव। यू कैन नॉट मूव अहेड विथाउट डूइंग इत्संज्ञा लोप। तदनन्तरं झि, प्रथमपुरुषे बहुवचने झि प्रत्ययः, सो नुद् झि। तदनन्तरं विकरण प्रत्ययः तुदादिभ्यः शः इत्यनेन श विकरणः, तत्र शकारस्य इत्संज्ञा। इदानीम् अत्र नुद् अनुद किमपि कार्यं नास्ति, गुणः निषिध्यते। So the nishedha sutras, it is not necessary that you have to write in prakriya, because you do not show any change. It doesn't cause any change. Atra vastutah puganta laghu padhasya cha ityanena gune prapte sarvadhatukam apit iti apitva nidvad bhavena niti cha iti guna nishedha bhavati. That is there, but in the prakriya, normal practice is to show the positive karyas. What happens? What does not happen, you have to understand. Lekhaniyam iti niyamah nasti, likhyate chet doshaya na. Atra nuda jhi iti punah vilikhya sarvadhatukam apit iti gitvad bhavena ngiti cha iti guna nishedhaha iti likhyate chet doshaha nasti. Lekhaniyam iti apeksha api nasti. So nuda anti jhontah iti jhasya antadeshah kriyate, nuda anti। ततः अतो गुणे इत्यनेन पररूपं क्रियते चेत् नुदन्ति इति रूपं सिद्ध्यति। त्रिपादिकार्यम् अत्र किमपि नास्ति। एवम् अद्य कानिचन रूपाणि दीयन्ते, सर्वम् अद्य यत् कृतं तदेव। सो भवसी दिव्यामि चिन्तयन्ति, अनेन क्रमेण प्रक्रिया लेखनीया। यू हैव टू फॉलो द ऑर्डर एंड द फॉर्मेट। सो परिवर्तनं किं सूत्रं तेन किं कार्यम् इति क्रमशः विलिख्य अभ्यासः करणीयः। सो यू कैन डू फॉर अदर्स आल्सो। वस्तुतः मया यदा अध्ययनं कृतं तदा सा यथा यथा पाठयति सर्वेषामपि प्रक्रियालेखनं कृतमस्ति, तेनैव क्रमेण कारयन्ति। सो आई स्टिल हैव रिसेंटली यदा मातृगृहं गतवती तत्र प्रायः 5 पुस्तकानि बिग नोटबुक्स इन इट, देयर इज ओनली तिङन्त प्रक्रिया विलिख्य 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 स्थापितं, किन्तु तत्र बहु उपयोगाय भवति। लिख्यते चेत् यथा समयस्य अभावेन मौखिकः अभ्यासः अपि कर्तुं शक्यते, किन्तु लिख्यते चेत् मनसि तिष्ठति। अतः यथाशक्ति अभ्यासं कुर्वन्तु। मया यद् दीयते दट् इज मिनिमम। You can do for all rupas, that is your wish. Okay. प्रश्नाः सन्ति चेत् पृच्छन्तु। अत्र एकः प्रश्नः पृष्टः, तत्र अभ्यासकार्ये अभ्यासे चर्च इति एकं सूत्रमस्ति। तत्र महाप्राणस्य अल्पप्राण आदेशः क्रियते, तत्र अभ्यासे चर्च इति सूत्रमस्ति। तच्च सूत्रं त्रिपाद्याम् अस्ति। So it is 8-4-54. तर्हि तत् अन्ते करणीयं वा इति। Ideally, yes, it is better to do it at the end, but sometimes, see, basically writing prakriya is for our convenience. The thing is, why we write tripadi karya at the end? Kimartham ante likhyate iti chet asiddham tatah purvam anyena karyena tasya nimittam nashyati chet tat karyam kartum na shakyate. तदर्थम अन्ते लेखनम इति उत्तमः अभ्यासः। किन्तु कदाचित् विस्मरणं भवति, विशिष्य अभ्यासकार्य विषये
तानि चत्वारि सूत्राणि क्रमशः लिख्यन्ते चेत् तत्र स्मरणे भवति, नो चेत् तत्र क्लेशः भवति इत्यतः तत्रैव लेखितुं शक्यते. There are a few exceptions like this because nothing which happens later will affect that particular karya. अभ्यासे चर्चयति भवत्येव, अतः तत्रैव लेखितुं शक्यते. But knowing that it is a tripadi karya and just to make sure you don't forget it, we do at the beginning. Ubhayatha api shakyate. Priya Bhagini. Namaste. In the homework, Chidir Dato, that ir gets its sanya. For that, iraha upasankyanam vartikam. That is the sutra given. But its sanya vachya. You said another sutram also, which is to be No, that is a vartika. So vartikas have, different ways of being written. For example, the sarvani vartikani vastutaha bhashye bhavanti. So bhashye ira upasankyanam iti, that is the original form of the vartika. But the problem is upasankyanam means you have to add. Kutra upasankyanam tena kim kriyate. When you take it out of context, it is difficult to know what exactly the vartika is saying. You just know that you have to add ir, but what do you do with ir, you don't know. So sometimes the vritti granthas, they slightly modify the form and say ira itsamya vacha, which means ir is getting itsamya. Tattu spashta pratipatyartham kriyate. उभयथापि लेखितुं शक्यते. अत्र पाठद्वयमपि अस्ति, क्लेशः नास्ति. अन्ये केऽपि प्रश्नाः सन्ति वा? अस्तु, तर्हि अत्र समापयामः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.